तनुवावधानः न ते महित्वमन्वश्नुवन्ति उभेते विद्मरसे पृथिव्या विचक्रमे शतच्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् एष गुह्यस्य विदस्थनामा अतो देवा अवन्तु नो यतो विचक्रमे पृथिव्या सप्तदामभिः इदं विष्णुर्विचक्रमे त्रेदानि दाधे पदम् समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपालाभ्यः ततो धर्माणि धारयन्नो विष्णोः कर्माणि पश्यतयतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा तद्विप्रासो वन्यवो जागवान् दस्सविन्धते विष्णोर्यत्परमं पदं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपां पुण्यावस्यावस्नो विवाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागुं हविषाय जामः वेदा विष्णोरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तत्सोनेति स्रव इच्छमानाः पुण्यगुष्टोकं यजमानाय वन्वती गुणाहि कृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानोऽस्तु ध्रुवादिशा विष्णुपत्न्यघोरास्येषाना सहसोया मनोता बृहस्पतिर्मातरिस्सन्धुवाना वातावहिनो गुणन्तु इष्टं भोदिवो धरुणः पृथिव्याम् अस्येषाना जगतो विष्णुपत्नी ॐ शान्तिः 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 भूमिरभूम्नाद्यौ वरिणान्तरिक्षं महित्वा उपस्थे ते देवैतेऽग्निमन्नादमन्नाध्यायारथे आयङ्गौः पुष्टिरक्तमेधसन्मातरं पुनः पितरं च प्रयन्सुवः तिगुं शब्दाविराजितवाः पतङ्गाय शिष्ये प्रत्यस्य वहर्जुभिः अस्य प्राणादपानत्यन्तश्चलतिरोचना व्यख्यन्महिषस्सुवः यत्त्वा क्रुद्धः परो वमन्युना यजवत्या सुकल्पमग्ने दत्तो पुनस्तोद्दीपयामसि यत्ते मन्युवोक्तस्य पृथिवी मनदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासुकी ब्रह्मवर्चसपितॄणां श्रोत्रं चक्षुर्वरः देवी हिरण्यगर्भिणी देवी प्रचोदरी सने सत्यायने सीता सौद्रवती सावित्री यानो देवी